अथाष्टादशोऽध्यायः। सूत उवाच यो वै द्रौण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहाद्भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपोत्थिताद्यस्तु तक्षकात् प्राणविप्लवात् न संमुमोहोरुभयात् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गम् विज्ञाताजितसंस्थितिः वैयासकेर्जहौ शिष्यो गङ्गायां स्वं कलेवरम् नोत्तमश्लोकवार्तानां जुषतां तत्कथामृतम् स्यात् सम्भ्रमो अन्तकालेऽपि स्मरतां तत्पदाम्बुजम् तावत्कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावदीशो महानुर्व्याम् आभिमन्यवयेकराट् यस्मिन्नहनियर्ह्येव भगवान् उत्ससर्जगाम् तदैवेहानुवृत्तोऽसौ अधर्मप्रभवः कलिः नानुद्वेष्टि कलिं सम्राट् सारङ्गैव सारभुक् कुशलान्याशु सिद्ध्यन्ति नेतराणि कृतानि यत् किं नु बालेषु शूरेण कलिनाधीरभीरुणा अप्रमत्तः प्रमत्तेषु यो वृको नृषु वर्तते उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेव कथोपेतं
आख्यानं यदपृच्छत आख्यानं यदपृच्छत आख्यानं यदपृच्छत या या कथा भगवतः या या कथा भगवतः या या कथा भगवतः कथनीयोरुकर्मणः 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 गुणकर्माश्रयाः पुंभिः गुणकर्माश्रयाः पुंभिः गुणकर्माश्रयाः पुंभिः संसेव्यास्तबुभूषुभिः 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 ऋषयवोचुः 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 सूतजीवसमाः सौम्य सूतजीवसमाः सौम्य सूतजीवसमाः सौम्य शाश्वतीर्विशदं यशः शाश्वतीर्विशदं यशः शाश्वतीर्विशदं यशः यस्त्वं शंससि कृष्णस्य यस्त्वं शंससि कृष्णस्य यस्त्वं शंससि कृष्णस्य मर्त्यानाम् अमृतं हिनः मर्त्यानाम् अमृतं हिनः मर्त्यानाम् अमृतं हिनः कर्मण्यस्मिन्ननाश्वासे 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 धूमधूम्रात्मनां भवान् धूमधूम्रात्मनां भवान् धूमधूम्रात्मनां भवान् आपाययति गोविन्द आपाययति गोविन्द आपाययति गोविन्द पादपद्मासवं मधु पादपद्मासवं मधु पादपद्मासवं मधु तुलयामलवेनापि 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 न स्वर्गं न पुनर्भवं न स्वर्गं न पुनर्भवं न स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्घस्य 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 मर्त्यानां किमुताशिषः मर्त्यानां किमुताशिषः मर्त्यानां किमुताशिषः को नाम तृप्येत् रसवित्कथायां को नाम तृप्येत् रसवित्कथायां को नाम तृप्येत् रसवित्कथायां महत्तमैकान्तपरायणस्य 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 नान्तं गुणानाम् अगुणस्य जग्मुः नान्तं गुणानाम् अगुणस्य जग्मुः नान्तं गुणानाम् अगुणस्य जग्मुः योगेश्वराये भवपाद्ममुख्याः योगेश्वराये भवपाद्ममुख्याः योगेश्वराये भवपाद्ममुख्याः तन्नो भवान् वै भगवत्प्रदानो तन्नो भवान् वै भगवत्प्रदानो तन्नो भवान् वै भगवत्प्रदानो महत्तमैकान्तपरायणस्य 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 हरेरुदारं चरितं विशुद्धं हरेरुदारं चरितं विशुद्धं हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन् शुश्रूषतां नो वितनोतु विद्वन् शुश्रूषतां नो वितनोतु विद्वन् स वै महाभागवतः परीक्षित् स वै महाभागवतः परीक्षित् स वै महाभागवतः परीक्षित् येनापवर्गाख्यम् अदभ्रबुद्धिः येनापवर्गाख्यम् अदभ्रबुद्धिः येनापवर्गाख्यम् अदभ्रबुद्धिः ज्ञानेन वैयासकिशब्दितेन ज्ञानेन वैयासकिशब्दितेन ज्ञानेन वैयासकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलम् भेजे खगेन्द्रध्वजपादमूलम् भेजे खगेन्द्रध्वजपादमूलम् तन्नः परम् पुण्यम् असंवृतार्थम् तन्नः परम् पुण्यम् असंवृतार्थम् तन्नः परम् पुण्यम् असंवृतार्थम् आख्यानम् अत्यद्भुतयोगनिष्ठम्
आख्यानम् अत्यद्भुतयोगनिष्ठम् आख्यानम् अत्यद्भुतयोगनिष्ठम् आख्याहि अनन्ताचरितोपपन्नम् आख्याहि अनन्ताचरितोपपन्नम् आख्याहि अनन्ताचरितोपपन्नम् पारीक्षितम् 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 भागवताभिरामम् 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 सूत उवाच सूत उवाच सूत उवाच अहो वयम् जन्मभृतोऽद्यः स्म अहो वयम् जन्मभृतोऽद्यः स्म अहो वयम् जन्मभृतोऽद्यः स्म वृद्धानुवृत्त्यापि विलोमजाताः वृद्धानुवृत्त्यापि विलोमजाताः वृद्धानुवृत्त्यापि विलोमजाताः दौष्कुल्यमाधिम् विधुनोति शीघ्रम् दौष्कुल्यमाधिम् विधुनोति शीघ्रम् दौष्कुल्यमाधिम् विधुनोति शीघ्रम् महत्तमानामभिधानयोगः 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 कुतः पुनर्गृणतो नाम तस्य कुतः पुनर्गृणतो नाम तस्य कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य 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 योऽनन्तशक्तिः भगवाननन्तो योऽनन्तशक्तिः भगवाननन्तो योऽनन्तशक्तिः भगवाननन्तो महद्गुणत्वाद् यमनन्तमाहुः महद्गुणत्वाद् यमनन्तमाहुः महद्गुणत्वाद् यमनन्तमाहुः एतावतालम् ननु सूचितेन एतावतालम् ननु सूचितेन एतावतालम् ननु सूचितेन गुणैरसाम्यानतिशायनस्य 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 हित्वेतरान् प्रार्थयतो विभूतिः हित्वेतरान् प्रार्थयतो विभूतिः हित्वेतरान् प्रार्थयतो विभूतिः यस्याङ्घ्रिरेणुम् जुषतेन भीप्सोः यस्याङ्घ्रिरेणुम् जुषतेन भीप्सोः यस्याङ्घ्रिरेणुम् जुषतेन भीप्सोः अथापि यत्पादनखावसृष्टम् अथापि यत्पादनखावसृष्टम् अथापि यत्पादनखावसृष्टम् जगद्विरिञ्चोपहृतार्हणाम्बः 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 शेषम् पुनात्यन्यतमो मुकुन्दात् शेषम् पुनात्यन्यतमो मुकुन्दात् शेषम् पुनात्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः को नाम लोके भगवत्पदार्थः को नाम लोके भगवत्पदार्थः यत्रानुरक्ताः सहसैव धीरा यत्रानुरक्ताः सहसैव धीरा यत्रानुरक्ताः सहसैव धीरा व्यपोह्य देहादिषु सङ्गमूढम् व्यपोह्य देहादिषु सङ्गमूढम् व्यपोह्य देहादिषु सङ्गमूढम् व्रजन्ति तत्पारमहंस्यमन्त्यम् व्रजन्ति तत्पारमहंस्यमन्त्यम् व्रजन्ति तत्पारमहंस्यमन्त्यम् यस्मिन्नहिंसोपशवस्वधर्मः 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 अहम् हि पृष्टोर्यमणो भवद्भिः अहम् हि पृष्टोर्यमणो भवद्भिः अहम् हि पृष्टोर्यमणो भवद्भिः आचक्ष आत्मावगमोऽत्र यावान् आचक्ष आत्मावगमोऽत्र यावान् आचक्ष आत्मावगमोऽत्र यावान् नभः पतन्त्यात्मसमम् पतत्रिणः नभः पतन्त्यात्मसमम् पतत्रिणः
नभः पतन्त्यात्मसमम् पतत्रिणः तथा समम् विष्णुगतिम् विपश्चितः तथा समम् विष्णुगतिम् विपश्चितः तथा समम् विष्णुगतिम् विपश्चितः एकदा धनुरुद्यम्य एकदा धनुरुद्यम्य एकदा धनुरुद्यम्य विचरन् मृगयाम् वने विचरन् मृगयाम् वने विचरन् मृगयाम् वने मृगान् अनुगतः श्रान्तः मृगान् अनुगतः श्रान्तः मृगान् अनुगतः श्रान्तः क्षुदितस्तृषितो भृशम् क्षुदितस्तृषितो भृशम् क्षुदितस्तृषितो भृशम् जलाशयमचक्षाणः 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 प्रविवेशतमाश्रमम् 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 तदर्शमुनिमासीनम् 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 शान्तम् मीलितलोचनम् शान्तम् मीलितलोचनम् शान्तम् मीलितलोचनम् प्रतिरुद्धेन्द्रियप्राणम् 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 मनोबुद्धिमुपारतम् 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 स्थानत्रयात् परम् प्राप्तम् स्थानत्रयात् परम् प्राप्तम् स्थानत्रयात् परम् प्राप्तम् ब्रह्मभूतम् अविक्रियम् ब्रह्मभूतम् अविक्रियम् ब्रह्मभूतम् अविक्रियम् विप्रकीर्णजटाच्छन्नम् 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 रौरवेणाजिनेन च रौरवेणाजिनेन च रौरवेणाजिनेन च विशुष्यत् तालुरुदकम् विशुष्यत् तालुरुदकम् विशुष्यत् तालुरुदकम् तथा भूतमयाचत तथा भूतमयाचत तथा भूतमयाचत अलब्धतृणभूम्यादिः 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 असम्प्राप्तार्घ्यसूनृतः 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 अवज्ञातमिवात्मानम् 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 मन्यमानश्चुकोपः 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 अभूतपूर्वः सहसा अभूतपूर्वः सहसा अभूतपूर्वः सहसा क्षुत्रिभ्याम् अर्धितात्मनः क्षुत्रिभ्याम् अर्धितात्मनः क्षुत्रिभ्याम् अर्धितात्मनः ब्राह्मणम् प्रत्यभूत् ब्रह्मन् ब्राह्मणम् प्रत्यभूत् ब्रह्मन् ब्राह्मणम् प्रत्यभूत् ब्रह्मन् मत्सरो मन्युरेव च मत्सरो मन्युरेव च मत्सरो मन्युरेव च स तु ब्रह्म ऋषेरंसे स तु ब्रह्म ऋषेरंसे स तु ब्रह्म ऋषेरंसे गतासुम् उरगम् रुषाम् गतासुम् उरगम् रुषाम् गतासुम् उरगम् रुषाम् विनिर्गच्छन् धनुष्कोट्या विनिर्गच्छन् धनुष्कोट्या विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् निधाय पुरमागमत् निधाय पुरमागमत् एष किम् निभृताशेषकरणो एष किम् निभृताशेषकरणो एष किम् निभृताशेषकरणो मीलिते क्षणः मीलिते क्षणः मीलिते क्षणः मृषा समाधिः आहोस्वित् मृषा समाधिः आहोस्वित् मृषा समाधिः आहोस्वित् किम् नु स्यात् क्षत्रबन्धुभिः किम् नु स्यात् क्षत्रबन्धुभिः किम् नु स्यात् क्षत्रबन्धुभिः तस्य पुत्रोऽतितेजस्वी तस्य पुत्रोऽतितेजस्वी तस्य पुत्रोऽतितेजस्वी विहरन् बालकोर्भकैः विहरन् बालकोर्भकैः विहरन् बालकोर्भकैः राज्ञागम् प्रापितम् तातम् राज्ञागम् प्रापितम् तातम् राज्ञागम् प्रापितम् तातम्
श्रुत्वा तत्रेदमब्रवीत् श्रुत्वा तत्रेदमब्रवीत् श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानाम् अहो अधर्मः पालानाम् अहो अधर्मः पालानाम् पीव्नाम् बलिभुजामिव पीव्नाम् बलिभुजामिव पीव्नाम् बलिभुजामिव स्वामिन्यगम्यद्दासानाम् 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 द्वारपानाम् शुनामिव द्वारपानाम् शुनामिव द्वारपानाम् शुनामिव ब्राह्मणैः क्षत्रबन्धुर्हि ब्राह्मणैः क्षत्रबन्धुर्हि ब्राह्मणैः क्षत्रबन्धुर्हि द्वारपालो निरूपितः द्वारपालो निरूपितः द्वारपालो निरूपितः सकतं तद्गृहे द्वास्तः सकतं तद्गृहे द्वास्तः सकतं तद्गृहे द्वास्तः सभाण्डं भोक्तुमर्हति सभाण्डं भोक्तुमर्हति सभाण्डं भोक्तुमर्हति कृष्णे गते भगवति कृष्णे गते भगवति कृष्णे गते भगवति शास्त्रयुत्पतगामिनाम् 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 तद्भिन्नसेतूनद्याहम् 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 शास्मि पश्यत मे बलम् शास्मि पश्यत मे बलम् शास्मि पश्यत मे बलम् इत्युक्त्वा रोषताम् राक्षो इत्युक्त्वा रोषताम् राक्षो इत्युक्त्वा रोषताम् राक्षो वयस्यान् ऋषिबालकः वयस्यान् ऋषिबालकः वयस्यान् ऋषिबालकः कौशिक्याप उपस्पृश्य कौशिक्याप उपस्पृश्य कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः वाग्वज्रं विससर्जः वाग्वज्रं विससर्जः इति लङ्घितमर्यादम् इति लङ्घितमर्यादम् इति लङ्घितमर्यादम् तक्षकः सप्तमेहनी तक्षकः सप्तमेहनी तक्षकः सप्तमेहनी दंशति स्म कुलाङ्गारम् दंशति स्म कुलाङ्गारम् दंशति स्म कुलाङ्गारम् चोदितो मे ततद्रुहम् चोदितो मे ततद्रुहम् चोदितो मे ततद्रुहम् ततोऽभ्येत्याश्रमम् बालो ततोऽभ्येत्याश्रमम् बालो ततोऽभ्येत्याश्रमम् बालो गले सर्पकलेवरम् गले सर्पकलेवरम् गले सर्पकलेवरम् पितरम् वीक्ष्य दुःखार्तो पितरम् वीक्ष्य दुःखार्तो पितरम् वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोदः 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 स वा आङ्गिरसो ब्रह्मन् स वा आङ्गिरसो ब्रह्मन् स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् श्रुत्वा सुतविलापनम् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रे उन्मील्य शनकैर्नेत्रे उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगम् दृष्ट्वा स्वांसे मृतोरगम् दृष्ट्वा स्वांसे मृतोरगम् विसृज्य पुत्रम् पप्रच्छ विसृज्य पुत्रम् पप्रच्छ विसृज्य पुत्रम् पप्रच्छ वत्स कस्माद्भिरोदिषि वत्स कस्माद्भिरोदिषि वत्स कस्माद्भिरोदिषि केन वाते अपकृतम् केन वाते अपकृतम् केन वाते अपकृतम् इत्युक्तः सन्न्यवेदयत् इत्युक्तः सन्न्यवेदयत् इत्युक्तः सन्न्यवेदयत् निशम्य शप्तम् अतदर्हम् नरेन्द्रम् निशम्य शप्तम् अतदर्हम् नरेन्द्रम् निशम्य शप्तम् अतदर्हम् नरेन्द्रम् स ब्राह्मणो नात्मजमभ्यनन्दत् स ब्राह्मणो नात्मजमभ्यनन्दत् स ब्राह्मणो नात्मजमभ्यनन्दत् अहो बताम् हो महदज्ञते कृतम् अहो बताम् हो महदज्ञते कृतम्
अहो बतांहो महदज्ञते कृतम् अल्पीयसि द्रोह उरुर्दमोद्धृतः अल्पीयसि द्रोह उरुर्दमोद्धृतः अल्पीयसि द्रोह उरुर्दमोद्धृतः न वै नृभिर्नरदेवम् पराख्यम् न वै नृभिर्नरदेवम् पराख्यम् न वै नृभिर्नरदेवम् पराख्यम् सम्मातुमर्हसि अविपक्वबुद्धे सम्मातुमर्हसि अविपक्वबुद्धे सम्मातुमर्हसि अविपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता यत्तेजसा दुर्विषहेण गुप्ता यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राणि अकुतो भयाः प्रजाः विन्दन्ति भद्राणि अकुतो भयाः प्रजाः विन्दन्ति भद्राणि अकुतो भयाः प्रजाः अलक्ष्यमाणे नरदेवनाम्नि अलक्ष्यमाणे नरदेवनाम्नि अलक्ष्यमाणे नरदेवनाम्नि रथाङ्गपाणावयमङ्गलोकः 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 तदा हि चौरप्रचुरो विनङ्क्ष्यति तदा हि चौरप्रचुरो विनङ्क्ष्यति तदा हि चौरप्रचुरो विनङ्क्ष्यति अरक्ष्यमाणो अविवरूधवत्क्षणात् अरक्ष्यमाणो अविवरूधवत्क्षणात् अरक्ष्यमाणो अविवरूधवत्क्षणात् तदद्य नः पापमुपैत्यनन्वयम् तदद्य नः पापमुपैत्यनन्वयम् तदद्य नः पापमुपैत्यनन्वयम् यन्नष्टनाथस्य वसोर्विलुम्पकात् यन्नष्टनाथस्य वसोर्विलुम्पकात् यन्नष्टनाथस्य वसोर्विलुम्पकात् परस्परम् घ्नन्ति शपन्ति वृञ्जते परस्परम् घ्नन्ति शपन्ति वृञ्जते परस्परम् घ्नन्ति शपन्ति वृञ्जते पशून् स्त्रियोर्तान् पुरुदस्य वो जनाः पशून् स्त्रियोर्तान् पुरुदस्य वो जनाः पशून् स्त्रियोर्तान् पुरुदस्य वो जनाः तदार्यधर्मश्च विलीयते नृणाम् तदार्यधर्मश्च विलीयते नृणाम् तदार्यधर्मश्च विलीयते नृणाम् वर्णाश्रमाचारयुतस्त्रयीमयः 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 ततोऽर्थकामाभिनिवेशितात्मनाम् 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 शूनाम् कपीनामिव वर्णसङ्करः शूनाम् कपीनामिव वर्णसङ्करः शूनाम् कपीनामिव वर्णसङ्करः धर्मपालो नरपतिः धर्मपालो नरपतिः धर्मपालो नरपतिः स तु सम्राट् बृहत्श्रवाः स तु सम्राट् बृहत्श्रवाः स तु सम्राट् बृहत्श्रवाः साक्षान्महाभागवतो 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 राजर्षिः हयमेधयाट् राजर्षिः हयमेधयाट् राजर्षिः हयमेधयाट् क्षुत्रिक्षमयुतो दीनो क्षुत्रिक्षमयुतो दीनो क्षुत्रिक्षमयुतो दीनो नैवास्मत्शापमर्हति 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 अपापेषु स्वभृत्येषु अपापेषु स्वभृत्येषु अपापेषु स्वभृत्येषु बालेन अपक्वबुद्धिना बालेन अपक्वबुद्धिना बालेन अपक्वबुद्धिना पापं कृतं तद्भगवान् पापं कृतं तद्भगवान् पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति सर्वात्मा क्षन्तुमर्हति सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः तिरस्कृता विप्रलब्धाः तिरस्कृता विप्रलब्धाः शप्ताः क्षिप्ता हता अपि शप्ताः क्षिप्ता हता अपि शप्ताः क्षिप्ता हता अपि
नास्य तत्प्रतिकुर्वन्ति नास्य तत्प्रतिकुर्वन्ति नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि हि तद्भक्ताः प्रभवोऽपि हि तद्भक्ताः प्रभवोऽपि हि इति पुत्रकृताघेन इति पुत्रकृताघेन इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः सोऽनुतप्तो महामुनिः सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा स्वयं विप्रकृतो राज्ञा स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् नैवाघं तदचिन्तयत् नैवाघं तदचिन्तयत् प्रायशः साधवो लोके प्रायशः साधवो लोके प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः परैर्द्वन्द्वेषु योजिताः परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति न व्यथन्ति न हृष्यन्ति न व्यथन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः यत आत्मा गुणाश्रयः यत आत्मा गुणाश्रयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे 18 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।